तेने ब्रह्महृदा मुह्यं धियं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोत्तर परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः शुश्रूषुभिस्तच्छना निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका विभावुकाः ततो ततो अभ्येत्य आश्रमं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठो रुरोदः सवा अनन्तरं कृष्णे गते भगवति शास्त्री उत्पतगामिनां तान् भिन्नसेतून् अद्याहं शास्मि पश्यत मे बलम् इत्युक्त्वा रोषतां राक्षः वयस्यान् ऋषिबालकान् कौशिक्य उपस्पृश्य वाग्वज्रं विससर्जः इतो लङ्घितमर्यादं तक्षकः सप्तमे हनि धक्ष्यति स्म कुलाङ्गारं चोदितो मे पितृद्रुहम् अयं पुनः अत्यन्तं मुख्यश्लोकः कथं वा शशाप इत्यस्य अयं श्लोकः वर्तते इतो लङ्घितमर्यादम् इतो लङ्घितमर्यादं तक्षकः सप्तमे अहनि धक्ष्यति स्म कुलाङ्गारं चोदितो मे पितृद्रुहम् इतः अद्यतनात् इतः इतः इति वर्तते इतः अद्यतनात् अह्नः सप्तमे अहनि अह्नः सप्तमे अहनि सप्तमे अहनि मया चोदितः मया प्रेरितः सन् अयं तक्षकः अर्थात् तन्नाम सर्पः कुलाङ्गारं कुलस्य नाशने वह्निस्थानीयं पितृद्रुहं पितृद्रुहं मम पितरं प्रति द्रोहकर्तारं परीक्षितं धक्ष्यति धक्ष्यति इत्यस्य भस्मीकरोति इत्यर्थः भस्मीकरिष्यति स्म इत्यनेन अत्र स्वसाक्ष्येव प्रमाणम् इति दर्शयति अतः इदानीम् एवं शशाप किं शशाप इत्यस्य इतो लङ्घितमर्यादं तक्षकः सप्तमे अहनि धक्ष्यति स्म कुलाङ्गारं चोदितो मे पितृद्रुहम् इतः एतस्मात् दिनात् अद्यतनात् अद्यतनात् सप्तमे अहनि मया चोदितः मया प्रेरितः सन् अयं तक्षकः लङ्घितमर्यादं लङ्घितः मर्यादः येन सः लङ्घितमर्यादः तादृशं भवन्तं लङ्घितमर्यादं कुलाङ्गारं कुलस्य विनाशने वह्निस्थानीयं पितृद्रुहं परीक्षितम् मम पितरम् उद्दिश्य द्रोहकर्तारं परीक्षितं धक्ष्यति भस्मीकरिष्यति इति दहति धक्ष्यति इति सः शशाप इतो लङ्घितमर्यादं तक्षकः सप्तमे अहनि धक्ष्यति स्म कुलाङ्गारं चोदितो मे पितृद्रुहम् दग्धं कुर्यात् इत्येकान्वयः लङ्घितमर्यादं कुलाङ्गारं कुलनाशकं मम पितृद्रुहं परीक्षितं नाम राजानं
धक्षति स्म दग्धं कुर्यात् धक्ष्यति इति यद्यपि लृट् लकारः स्म शब्द सामर्थ्यात् यद्यपि लोट अर्थः बोद्धव्यः अत्र दक्ष्यति स्म इति वर्तते अर्थात् दक्ष्यति स्म इति शब्द प्रयोग दग्धं कुर्यात् इति लोट अर्थः अत्र बोद्धव्यः एवञ्च भागवत प्रधान राजदहनेपि सामर्थ्य प्रदर्शनाय अयं स्म इति प्रयोगः इत्यपि अस्माकं ज्ञातव्यम् यतः स तु परीक्षित राजः भागवत प्रधानो वर्तते श्रीकृष्णस्य अनुग्रहं प्राप्तवान् श्रीकृष्णेन उज्जीवितवान् अतः तादृश परीक्षितं प्रति अयं शशाप किल अतः अतीव सामर्थ्यं बालके वर्तते इति तत्सामर्थ्य दोतनाय दक्ष्यति स्म इति प्रयोगः कृतः हितोल्लङ्घितमर्यादं दक्ष्यति स्म दक्ष्यति कः दक्ष्यति तक्षकः दक्ष्यति तक्षकः तक्षकः कं दक्ष्यति पितृद्रहं कीदृशं पितृद्रहं लङ्घितमर्यादं पुनः कीदृशं कुलाङ्गारं कुलाङ्गारं लङ्घितमर्यादं कुलाङ्गारं पितृदहं तक्षकः दक्ष्यति इति कस्य पितृद्रुहं मे पितृद्रुहं कदा अहनि पुनः कदा कथं भूते अहनि सप्तमे अहनि कस्मादारभ्य सप्तमे अहनि इतः एवञ्च इतः सप्तमे अहनि अयं तक्षकः लङ्घितमर्यादं कुलाङ्गारं पितृद्रुहं मे पितृद्रुहं मे चोदितः मया चोदितः इत्यर्थः मया चोदितः दक्ष्यति स्म दक्ष्यति दग्धं कुर्यात् इत्यन्वयः ततो अभ्येत्य आश्रमं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठो रुरादः अनन्तरम् आश्रमं प्रति गतः ततः गले सर्पकलेवरं कण्ठस्थित मृतसर्पशरीरं दृष्ट्वा पितरं दृष्ट्वा मुक्तकण्ठः इत्यस्य उच्चैः रुरोद अत्यन्तम् उच्चैः रुरोद मुक्तकण्ठः रुरोद दुःखार्तः अत्यन्तं दुःखेन आर्तः वर्तते मम पितुः एवं तिरस्कारः सञ्जातः इति अत्यन्तं दुःखेन आर्तः अतः ततः दुःखार्तः बालः आश्रमम् अभ्येत्य पितुः कण्ठे गले सर्पकलेवरं अथवा गले सर्पकलेवरं पितरं वीक्ष्य अत्यन्तं दुःखार्तः सन् मुक्तकण्ठः रुरोदः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापितम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा चांसे मृतोरगम् अनन्तरम् आङ्गिरसकुलोत्पन्नः वर्तते अयं शमीक ऋषिः अतः आङ्गिरसः ब्रह्मन् आङ्गिरसकुलोत्पन्नः सः शमीकोऽपि सुतस्य विलापिनं सुतस्य विलापितं अर्थात् सुतस्य रोदनं श्रुत्वा सः अनन्तरं श्रुत्वा किं कृतवान् आङ्गिरसः ब्रह्मन् सुतविलापितं श्रुत्वा
नेत्रे शनकैः नेत्रे उन्मील्य अत्यन्तं शनकैः नेत्रे उन्मील्य सः समाधिस्थः यद्यपि वाचा न उद्बोधनीय इत्यतः रोदनम् उच्चैः कृतं समाधिस्थः वर्तते मम पिता अस्य उत्थानं न भवेत् इत्यनेन कारणेन अत्यन्तम् उच्चैः रोदनं कृतवान् एवञ्च तादृशरोदनस्य श्रवणेन सः पिता सः किम् अकरोत् तदानीं स वा आङ्गिरसः विलापितं श्रुत्वा उन्मील्य नेत्रे उन्मील्य शनकैः हंसे मृतोरगं दृष्ट्वा अनन्तरं पुनः उत्तरत्र श्लोके अन्वयः भवति सः शमीकोऽपि सुतविलापितं रोदनम् उरगं विसृज्य परिहृत्य कस्मात् हेतोः विरोधिषि इति पुत्रं पप्रच्छ इति अन्वयः किं कारणं रोदनस्य कारणं किम् इति सः पप्रच्छ तदेव उच्यते उत्तरत्र तद्वर्तते उन्मील्य शनकैर्नेत्रे दृष्ट्वा चांसे मृतोरगं विसृज्य पुत्रं पप्रच्छ वत्स यस्मात् विरोधिषि हे वत्स यस्मादित्यस्य कस्मादित्यर्थः कस्माद् विरोधिषि कस्मात् त्वं विरोधिषि रोदनं करोषि इत्यर्थः इति पप्रच्छ पुत्रं पप्रच्छ विसृज्य अंसे मृतोरगं विसृज्य पुत्रं पप्रच्छ कस्माद् विरोधिषि केन वा ते विप्रकृतम् इत्युक्तः सः न्यवेदयत् केन वा ते विप्रकृतं तव विपरीतं केन कृतं वर्तते कुतो वा रोदनं करोषि इति वत्सम् उवाच अयम् आङ्गिरसकुलोत्पन्नः शमीकः ऋषिः तदानीम् इत्युक्तः सः पुत्रः न्यवेदयत् सर्वम् उक्तवान् तदेव उच्यते अनन्तरं निशम्य शप्तम् अतदर्हं नरेन्द्रं सब्राह्मणो नात्मजम् अभ्यनन्दत् अहो बतांहो महदज्ञते कृतम् अल्पीयसि द्रोह उरुश्रमो धृतः अत्यन्तं सज्जनः वर्तते अयं शमीकऋषि अतः पुत्रमेव निन्दति इदानीम् अतदर्हं तस्य शापस्य सः अर्हो न राजा एवञ्च अतदर्हः तस्य अर्हः योग्यः न भवति इति अतदर्हः तं राजानं न केवलं न राजानम् अतदर्हं नरेन्द्रं शप्तं निशम्य तं प्रति पुत्रः शापं दत्तवान् शशाप इति शप्तं तं नरेन्द्रं सः निशम्य श्रुत्वा अन्ये बालाः तत्र बालकाः आसन् ते पुनः ऊचुः एवञ्च तन्निशम्य सब्राह्मणः नात्मजम् अभ्यनन्दत् स्वकीयपुत्रं न अभ्यनन्दत् किन्तु अनिन्दच्च सः न तं पुरश्चकार किं कृतवान् अहो बत अंहो महदग्न ते कृतम् अल्पीयसि द्रोहे उरुश्रमः धृतः सः वदति अहो अत्यन्तम् आश्चर्यम् अम्हः अर्थात् पापं कियद्वर्तते कियदाचरितं राज्ञा पापम् इति चेत्
अहं हः पापं पुनः अल्पीयसि द्रोहे द्रोहे अल्पीयसि बत अंहो महदग्न तदेव उच्यते अल्पीयसि पापे अल्पीयसि अत्यन्तम् अनुतमे अल्पतरे इत्यर्थः अल्पतरे द्रोहे अपराधे कृते सति पुरुश्रमः महान् दुःखः पुरुश्रमः महान् दुःखः धृतः तेन राज्ञा मां प्रति द्रोहः समाचरितः सत्यं परन्तु अयं द्रोहः अल्पीयान् वर्तते अल्पतरो वर्तते तादृशद्रोहम् उद्दिश्य पुरुश्रमः धृतः महान् दुःखः महान् दुःखः त्वया धृतो वर्तते अहो बत इति कष्टम् अहो आश्चर्यं बत इति कष्टम् इत्यर्थः अहो इति अतः तदुच्यते अहो बत अंहः महत् अग्नते कृतं ते महत् ते हे अग्न इति तं प्रति संबोधनं हे अग्न ते महत् अंहः कृतं त्वया पुनः अत्यन्तं पापं समाचरितम् इति राजानम् उद्दिश्य नोक्तवान् स्वकीयसुतम् उद्दिश्य शमीक ऋषिः इदानीम् उक्तवान् यद्यपि अपराधं कृतवान् कः राजा परन्तु राज्ञा यदाचरितं तद् अत्यन्तम् अल्पमेव वर्तते तदर्थं त्वया पुनः महान् महच्छापं दत्तमस्ति अतः त्वयैव इदानीं पापं समाचरितं राज्ञा यदाचरितं तद् अतीव अल्पः वर्तते इत्येव अत्र शमीक ऋषिः उवाच निशम्य शप्तम् अतदर्हं नरेन्द्रं सब्राह्मणो नात्मजमप्यनन्दते अहो बतांहो महदग्नते कृतम् अल्पीयसि द्रोह पुरुश्रमः धृतः पुरुश्रमो धृतः न वै नृभिः नरदेवः अपरा अपरा न वै नृभिः नरदेवोपराध्यः तं शप्तुमर्हसि अविपक्वबुद्धे यत्तेजसा दुर्विषहेत गुप्ता विन्दन्ति भद्राण्यकुतो भयाप्रजाः त्वया पापं कृतम् इति पूर्वमेव उक्तं शमीक ऋषिणा किं पापं कृतम् इति चेत् तदेव हेत्वन्तरम् इदानीं वदति एकः हेतुः तत्र प्रतिपादितः यतः राज्ञा आचरितः दोषः अत्यल्पो वर्तते अल्पमं दोषम् उद्दिश्य महच्छापं दत्तम् अतः एकः दोषः त्वया समाचरितः अपरश्च दोषः वर्तते इति हेत्वन्तरमप्याह न वै नृभिः नरदेवो अपराध्यः वै शब्दः धर्मशास्त्रप्रसिद्धिद्योतनार्थम् अत्र वै इति वर्तते नरदेवः नराणां देवः स्वामी भवति राजा तदधीनैः नृभिः वयं पुनः सर्वे नराः राजाधीनाः वर्तन्ते अतः तदधीनैः नृभिः नापराध्यः वयं पुनः तदधीनाः कथं वा राजानम् उद्दिश्य अपराधं कर्तुं प्रभवामः वयम् अस्माकं तादृश सामर्थ्यं नास्ति अधिकारोऽपि नास्ति
अतः राजानम् उद्दिश्य अस्माभिः अपराधः नैव समाचरणीयः। अतः अपराध्यः अतः कथं त्वं शप्तुमर्हसि नापराध्यः अतः कथं त्वं शप्तुमर्हसि न वयं तम् उद्दिश्य अपराधं कर्तुं समर्थाः। एवं स्थिते भवान् पुनः हे पुत्र तदेव उच्यते हे पुत्र इत्यत्र हे अविपक्व बुद्धे तव बुद्धिः अत्यन्तं पक्वान् अविपक्व बुद्धे इति तदुक्तं कथं त्वं शप्तुमर्हसि स्वामिद्रोहस्य पापसाधनत्वात्। अस्माकं स्वामी भवति राजा एवञ्च स्वामिनम् उद्दिश्य त्वया पुनः शापदानेन पापं समाचरितम् अपराधः समाचरितः एवञ्च स्वामिद्रोहस्य पापसाधनत्वम् तद्द्रोहे कृतघ्नता च भवति। राज्ञां यदि द्रोहं कुर्मः द्रोहे कृतघ्नता च भवति। बहुको उपकारं करोति अस्मान्नुद्दिश्य यः अस्मान्नुद्दिश्य उपकारं करोति तं प्रति प्रत्युपकारः करणीयः। यदि न भवति प्रत्युपकारः तर्हि अपराधं कर्तुं न वयं प्रभवामः। अपराधः कदापि नैव करणीयः। यदि उपकारं पुरुषम् उपकृतम् उपकारवान् सः उपकारकर्ता उपकारकर्तारम् उद्दिश्य यदि अपकारं क्रियते तर्हि वयं कृतज्ञाः इति भवामः। अतः कृतज्ञता दोषः कृतज्ञता च भवति इत्याह। यत्तेजसा दुर्विद विषहेत यत्तेजसा यस्य राज्ञः तेजसा सामर्थ्येन अकुतोभयाः प्रजाः भद्राणि गुप्ताः सन्तः गुप्ताः भद्राणि विन्दन्ति तदेव उच्यते। अकुतोभयाः प्रजाः यद्यपि प्रजानां भयमेव न भवति यस्मात् कस्मादपि तादृश अकुतोभयाः प्रजाः इदानीं सञ्जाताः कुतः राजा वर्तते राजा प्रजानां रक्षणं करोति अतः अकुतोभयाः प्रजाः भद्राणि विन्दन्ति कल्याणानि विन्दन्ति मङ्गलानि विन्दन्ति प्राप्नुवन्ति कथं राज्ञा गुप्ताः राज्ञा रक्षिताः प्रजाः एवञ्च राज्ञा रक्षिताः गुप्ताः रक्षिताः अकुतोभयाः प्रजाः भद्राणि विन्दन्ति यत्तेजसा दुर्विषहेत यस्य राज्ञः तेजसा सामर्थ्येन यत्तेजसा ते गुप्ताः सन्तः प्रजाः अकुतोभयाः प्रजाः भद्राणि विन्दन्ति। अतः तादृश राजानम् उद्दिश्य यदि वयम् अपराधं कुर्मः तर्हि महते दोषाय प्रकल्पते इति तदुच्यते। अत्र तदेव उच्यते न कुतोपि भयं यासान्ताः अकुतोभयाः प्रजाः भद्राणि विन्दन्ति लभन्ते केन दुर्विषहेण राज्ञः तेजसा दुर्विषहेण इति भवेत् एता इति वर्तते अत्र दुर्विषहेण यत्तेजसा दुर्विषहेण दुर्विषहेण यस्य राज्ञः तेजसा अन्यैः धर्तुमेव न शक्यते तादृशं तेजः राज्ञा धृतं वर्तते। एवञ्च अन्यैः दुर्विषहेण यस्य राज्ञः तेजसा गुप्ताः रक्षिताः प्रजाः न कुतोपि भयं विन्दन्ति अकुतोभयाः प्रजाः भद्राणि विन्दन्ति लभन्ते। अतः बहुश्रेयः अविवक्षया भद्राणि इति अत्र प्रयोगः अस्माभिः कृतः इति उच्यते। अतः शमीक ऋषिः स्वसुतम् अनिन्दत्
तादृशराजानम् उद्दिश्य इतोलङ्घितमर्यादं तक्षकः सप्तमे हनि दक्षति स्म कुलाङ्गारं चोदितो मेऽपि तद्राम् इति शशाप किल तत् तम् उद्दिश्य तत्स्वीकृत्य तदनुसारेण शमीकृषिः स्वसुतम् एव एवम् अनिन्दत् निशम्य शप्तम् अददरहं नरेन्द्रं तब्राह्मणो नात्मजम् अभ्यनन्दत् अहो पतांहो महदग्नते कृतम् अल्पीयसि द्रोह उरुश्रमो धृतः न वै नृभिः नरदेवो अपराध्यः न वै नृभिः नरदेवो अपराध्यः अस्माकं पुस्तके परा आख्यम् इति लिखितम्। अस्माकं पुस्तके इदानीं समीचीनं करोमि। न वै नृभिः नरदेवो अपराध्यः तं शप्तुम् अर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राणि अकुतो वया प्रजाः दुर्विषहेण दुर्विषहेण नन्ति भद्राण्यकुतो वया तं नरदेवो समीचीनम्। भवतां पुस्तके किं वर्तते? न वै नृभिर्नरदेवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे। अन्यत् समम्। परन्तु अयमेव अर्थः, तत्रापि विशेषः नास्ति। न वै नृभिर्नरदेवो अपराध्यः तं शप्तुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ताः विन्दन्ति भद्राण्यकुतो वयः प्रजाः इति उक्तवान्। अरक्ष्यमाणे नरदेवनाम्नि रथाङ्गपाणौ अयमङ्गलोकः तदा हि चोरप्रचुरो विनङ्क्ष्यति अरक्ष्यमाणो विवरूथवत्क्षणात् इति उच्यते। हरे नमः। वक्तव्यं वा अयं श्लोकः? मया अयं श्लोकः केन वक्तव्यम्? व्याख्यातव्यः। अरक्ष्यमाणे नरदेवनाम्नि तदेव उच्यते इदानीम्। अरक्ष्यमाणे नरदेवनाम्नि नरदेव अन्तर्यामित्वात् नरदेवनाम्नि नरदेवः इति कस्य नामधेयं? नरदेवः इति श्रीकृष्णस्य नामधेयं वर्तते। कुतः? सर्वान् नरान् उद्दिश्य देवः वर्तते भगवान् श्रीकृष्णः एव। अयं राजा एवमेव लौकिकरीत्या नरदेवः इति उच्यते। अस्मिन् राज्ञे साक्षात् नरदेवः श्रीकृष्णः वर्तते। तदेव उच्यते नरदेव अन्तर्यामित्वात् नरदेवनाम्नि नरदेवः इति नाम यस्य वर्तते सः नरदेवनामा। तस्मिन् नरदेवनाम्नि कस्मिन्? रथाङ्गपाणौ। रथाङ्गपाणिः कः? रथाङ्गः चक्रं, चक्रं पाणौ यस्य सः चक्रपाणिः, रथाङ्गं पाणौ यस्य सः रथाङ्गपाणिः श्रीकृष्णः विष्णुः। एवञ्च विष्णोः नरदेवः इति नाम वर्तते। एवञ्च नरदेवनाम्नि रथाङ्गपाणौ विष्णु अरक्षमाणे पालनम् अकुर्वाणे सति यदि सः पालनं न करोति तदा तदानीम् एव अयम् अरक्ष्यमाणः अपाल्यमानाः भवन्ति प्रजाः। अपाल्यमानः अरक्ष्यमाणः लोकः
कीदृशः लोकः चोरप्रचुरः लोकः जनः विवरूथवत् तदुच्यते विवरूथवत् विवरूथ इत्यस्य किम् अर्थः यत्र अत्र आचार्यैः भाष्ये उक्तं विवरूथवत् रक्षारहित सेनावत् यस्य सेना यस्याः सेनायाः रक्षकः यदि न भवति तर्हि सेनाधिपतिः यदि सेनायाः न भवति तर्हि सेना किं करोति निदेशक अभावेन किमपि कर्तुं सामर्थ्यं न भवति तद्वदिव सेनारक्षक सेनावत् रक्षारहित सेनावत् क्षणात् विनङ्क्ष्यति सर्वं लोकः लोकः सर्वं नष्टो भवति इति उच्यते अत्र अर्थात् व्यतिरेकम् अपि आह राज्ञाम् अभावे किं भविष्यति लोके इत्यपि इदानीं वदन्ति सेना वराकिणी प्रोक्ता इति वर्तते पराकिणी पराकिणी इत्यस्य अर्थः कः सेना इत्यर्थः एवञ्च विवरूथवत् इति वरूतः नाम गुप्तिः उच्यते अतः वरूथवत् विवरूथवत् इत्यस्य अर्थः कः विवरूथवत् इत्यस्य अर्थः तदेव गुप्तिः तेन विगतः वरूतः रक्षणं यस्य तद्विवरूथं रक्षकरहितम् इत्यर्थः रक्षकरहितं सेनावत् इत्यर्थः अरक्षमाणे नरदेवनाम्नि रथाङ्गपाणो अयमङ्गलोकः तदा हि चोरप्रचुरो विनङ्क्षति अरक्षमाणे विवरूथवत्क्षणात् इति उच्यते सेना पराकिणी प्रोक्ता वरूथो गुप्तिरुच्यते इति अभिधानकोशे एवं लिखितमस्ति अतः गुप्तिः नाम रक्षणं तेन विगतः वरूतः रक्षणं यस्य तत् विवरूथं रक्षकरहितं वस्तु रक्षकरहितं वस्तु किं भवति नष्टं भवति अस्माकं गृहे किञ्चित् वस्तु भवति तद्वस्तु यदि रक्षको न भवति वस्तुनः रक्षणार्थं तर्हि तद्वस्तु किं भवति विनष्टं भवति तद्वदेव अस्य लोकस्य रक्षकः कः राजा यदि राजा न भवति चोरप्रचुरः अयं लोकः नष्टो भवति बहवः चोराः समुत्पद्यन्ते लोके तेषां चोराणां निग्रहार्थं राजा अत्यन्तम् आवश्यकः यदि राजा न भवति चोराः भवन्ति अयं लोकः कीदृशः भवति चोरप्रचुरः अयं लोकः भवति अतः तेन अयं लोकः नष्टो भवति कथं विवरूथवत् इति उक्तम् अर्थात् रक्षकरहितवत् विगतः वरूतः रक्षणं यस्य तद् विवरूतं रक्षकरहितं वस्तु तद्वत् भवति इति उक्तम् तदेव अत्र उच्यते नरदेवान्तर्यामित्वात् नरदेवनाम्नि रथाङ्गपाणो अर्थात् चक्रहस्ते विष्णु अरक्षमाणे सती हे अंग अयं लोकः चोरप्रचुरः स्यात् बहवः चोराः अत्रस्मिन् लोके भवन्ति यस्मात् रक्षमाणः तदा हि चोरप्राचुर्ये सति क्षणाद् अविलम्बेन विनङ्क्ष्यति नाशमिष्यति चोरप्राचुर्ये सति अरक्षमाणः अयं लोकः यदि चोरप्राचुर्ये सति चोराः यदि बहवः भवन्ति तर्हि
अयं लोकः क्षणात् अविलंबेन विनङ्क्षति नाशम् आप्नोति नाशमेष्यति जगत्पालक विष्णुअधिष्ठानत्वाच्च जगत्पालकः कः यद्यपि साक्षात् विष्णुः सः विष्णुः कुत्र वर्तते इदानीं परीक्षित राजनि वर्तते विष्णुः अतः परीक्षित राजे विष्णुरस्ति यतः राजा पुनः राजनी भगवान् श्रीकृष्णः भवति सर्वदा अतः विष्णुधिष्ठानत्वाच्च नायम् अपराध्यः अतः तं प्रति वयम् अपराधं कर्तुं न शक्नुमः न कदापि अस्माभिः राजा अपराध्यो भवति इति सूचयितुं नरदेवनाम्नि इति उक्तम् नरदेवनाम्नि रथाङ्गबाणो इत्यपि उक्तम् रथाङ्गबाणो इति कुतः चक्रहस्तः कः विष्णुः अतः नरदेवनाम्नि रथाङ्गबाणो इत्यनेन अयं राजा इति राजानमुद्दिश्य न केवलम् उच्यते नरदेवः साक्षात् विष्णुः स एव अस्मिन् राजे अर्थात् अस्मिन् राज्ञि स एव वर्तते इति उच्यते अरक्षमाणे नरदेवनाम्नि रथाङ्गपाणो अयमङ्गलोकः तदा हि चोरप्रचुरो विनङ्क्षति अरक्ष्यमाणः विवरूथवत्क्षणात् तदध्यनः पापम् उपैत्यनन्वयम् यन्नष्टनाथस्य पशोर्विलुम्पगाः परस्परं घ्नन्ति शपन्ति वृञ्जते पशून् स्त्रियः अर्थान् पुरदस्य वः जनाः तदेव उच्यते लोके च लोके किं भवति चोरैः विनाशिते सति तत्पापम् अस्माकमेव स्यात् यदि चोराः लोके प्रचुराः भवन्ति चोरैः यदि लोकः अर्थात् जनः यदि चोरैः आक्रम्यते तर्हि तस्य पापं कस्य भवति हे शृंगी प्रति वदति हे शृंगी तव प्रति पापं भवति यतः भवता शप्तः अयं राजा अवश्यं मरणं प्राप्नोति यदि राजा मरणं गच्छति यदि राजा मृतिं गच्छति तर्हि लोके चोराः भवन्ति अधिकतया ते चोराः किं कुर्वन्ति जनान् घ्नन्ति जनान् नाशयन्ति एवञ्च सज्जनानां नाशेन यत् पापं भवति तत् पापस्य कारणं कः भवति भवान् एव भवति इति शमीक ऋषिः पुत्रं प्रत्येव वदति अस्माकमेव स्यात् तदेव चेत् तदज्ञनः पापमुपैति अत्र पशुशब्दः वर्तते यन्नष्टनाथस्य पशोर्विलुम्पकाः पशुशब्दः न प्रसिद्धपशुपरः प्रगतसङ्गतः ततः अत्र विवक्षितं तदत्वं प्रमाणेनैव दर्श्यते विराट् विड्राष्टम् इति विड्राष्टं पशुरुत्सेको भ्रमरश्चेति कथ्यते इति विड् राष्ट्रं पशुः उत्सेकः भ्रमरश्च कथ्यते इति अतः एतदुच्यते सा च नष्टनाथस्य यदि पालकः नष्टनाथस्य पशोः पालकरहितस्य पशोः पशुः इति अत्र राष्ट्रम् उच्यते अतः पालकरहितस्य पशोः इत्यस्य अर्थः कः राष्ट्रस्य
राष्ट्रस्य यत् यस्मात् विलुम्पकाः भवन्ति, नाशकाः के भवन्ति, चोरादयः भविष्यन्ति, तत्तस्मादद्य नः अस्माकम् अनन्वयम् अस्मत्सम्बन्ध अयोग्यं संतत विरोधि वा पापम् उपैति। अनन्वयं पापम् अस्माकम् उपैति तेन इति उच्यते। यद्यपि साक्षात् अस्माभिः पापं नैव समाचरति, परन्तु राजानम् उद्दिश्य शापं दत्तवान् भवान्, त्वच्छापेन राजा मृतः, तेन राष्ट्रं सर्वं नष्टम्, एवञ्च यत् पापं समुत्पन्नं तस्य पापस्य भागिनः वयमेव इति उच्यते। अनन्वयम् अस्मत्सम्बन्ध अयोग्यं संतत विरोधि वा पापम् उपैति। विलुम्पकाः इत्युक्तम्। विलुम्पनमेव विलुम्पकाः इत्यस्य अर्थः कः इत्यस्य तदेव उच्यते। परस्परं घ्नन्ति शपन्ति वृञ्जते इति उक्तम्। पुरुषं शपन्ति उपालभन्ते, शपन्ति इत्यस्य उपालभन्ते इत्यर्थः। अत्यन्तं कठिनशब्दैः परस्परम् उपालभन्ते इत्यर्थः। पुरुषं पुरुषवचनानि कथयन्ति परस्परम् इति अर्थः। पुरुषं वदन्ति। पश्वादीन् वृञ्जते, वृञ्जु अपहरणे इति धातुः, अतः पशून् वृञ्जते अपहरन्ति। पुरवः बहवः, दस्यवः चोराः येषां ते, तदेव उच्यते। पुरदस्यवः, पुरवः, पुरवः इत्यस्य अर्थः कः? पुरदस्यवः इत्यत्र नगरदस्यवः, नगरचोराः इति अर्थः वर्तते। अपरः अर्थः पुरदस्यवः इत्यत्र पुरवश्चते पुरवश्चते दस्यवश्च पुरदस्यवः, पुरदस्यवः बहवः चोराः इत्यर्थः। पुरदस्यवः जनाः इति येषां ते पुरदस्यवः जनाः, अर्थात् बहवः चोराः अत्र उपलभ्यन्ते इत्यर्थः। तदद्यनः पापमुपैत्यनन्वयं यन्नष्टना तस्य पशोर्विलुम्पका। परस्परं घ्नन्ति शपन्ति, पशून् वृञ्जते, स्त्रियः अर्थान् वृञ्जते अपहरन्ति इत्यर्थः। स्त्रियः अपहरन्ति, अर्थान् वृञ्जते, पशून् वृञ्जते, पुरदस्यवः जनाः भविष्यन्ति। अतः अस्माकं कृते अत्यन्तं पापं भवति इति शमीकऋषिः स्वपुत्रमेव इदानीं वदति। तदद्यनः पापमुपैत्यनन्वयं यन्नष्टना तस्य पटोर्विलुम्पका। परस्परं घ्नन्ति ठपन्ति वृञ्जते पटून् स्त्रियो अर्थान् पुरदस्य वो जनाः। पश्वादि हंतृ शिक्षा न क्रियते तदा आर्याणां शिष्टानां सम्मतः धर्मः अधिकृतानाम् अनुष्ठातॄणां नृणां विलीयते। तदेव उत्तरत्व उच्यते। नष्टनादस्य पालकरहितस्य पशोः राष्ट्रस्य चोरादयः विलुम्पकाः नाशकाः भवन्ति। यस्मात् तस्मात् अद्यनः अस्माकं ननु अनन्वयम् अनुपमम् असदृशम् अन्वय विरोधी कुल विरोधी संतति नाशकरं वा पापम् उपैति। तदेव विवृणोति इदानीं। वृञ्जते अपहरन्ति छिन्दन्ति इत्यर्थः। दसृहिंसायाम् इति धातोः नगरनाशकाः इत्यर्थः। दसृहिंसायाम् इति वर्तते। तेन धातुना समुत्पन्नः दस्यवः, हिंसा
हिंसा हिंसाकराः ते दस्यवः नगरनाशकाः पुरगतौ इति धातुः वर्तते। तस्मात् धातोः इतस्ततः यात्रा विघ्नकराः इति वा गतौ इति पुरदस्यवः इत्यत्र यात्रा विघ्नकराः ते दस्यवः पशून् हन्ति घ्नन्ति स्त्रियः शपन्ति उपालभन्ते धर्षयन्ति अर्थान् वृञ्जते एवं भवति। अतः त्वया शप्तः राजा यदि मरणं गच्छति तर्हि अस्माकमेव अनन्वयम् असदृशं कुलनाशकरं पापं सन्ततिनाशकरं पापम् अस्माकम् उपैति इति राजा इति शमीकः ऋषिः स्वपुत्रं प्रति उवाच। हरये नमः। श्रीकृष्णार्पणमस्तु।